श्रीहरि विष्णु के 1000 नाम की महिमा। श्री हरि विष्णु जी के 1000 नाम की महिमा। इन नामों का संस्कृत रूप विष्णु सहस्रनाम के प्रतिरूप में विद्यमान है। विष्णु सहस्रनाम पाठ करने वाले व्यक्ति को धन, धान्य, सुख, समृद्धि, ऐश्वर्य, सफलता, आरोग्य और सौभाग्य प्राप्त होता है और मनोकामना पूरी होती है। वीडियो में आगे बढ़ने से पहले चैनल पर नए आए हैं तो चैनल को लाइक, सब्सक्राइब और शेयर अवश्य करें। धन्यवाद। आइए विष्णु सहस्रनाम पाठ श्रवण करते हैं। नमो भगवते वासुदेवाय। नम विश्वण विष्णु वषट्कारो भूत भव्य भवत प्रभुः भूतकृत भूतभृत भावो भूतात्मा भूत भावनः पूतात्मा परमात्मा च मुक्ताना परमगतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदा नेता प्रधान पुरुषेश्वरः नारसिंहः पुः श्रीमान केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणु भूतादि निधि अव्ययः संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभूः शंभो आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिक्कुब्धाम पवित्रं मंगलम परं ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान् सुरेशः शरणः शर्म विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धियः सर्वादि अच्युतः वृषाक्पि अमेयात्मा सर्वयोगविनिःसृतः वसु वसुम्नाः सत्यः समात्मा सम्मितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणु वरारोहो महात्पाः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदव्यंगो वेदांगो वेदवित् कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्ट्र चतुर्भुजः भ्राजिष्णु भोजनम भोक्ता सहिष्णु जगदादिजः अंघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाद्युतिः अनिर्देशवपुः श्रीमान अमेयात्मा महादृधृक् महेशवासो महीभर्ता श्रीनिवासः सतागतिः अनिरुद्धः सुरानंदो गोविंदो गोविदाम्पतिः मरीचि दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुत्पाः पद्मनाभः प्रजापतिः अमृत्योः सर्वदृक् सिंहः संधाता संधिमान स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुः गुरुत्मो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पति उदार्धीः अग्रणी ग्रामणीयः श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वहनीयः अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सकृतः साधु जहनु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुरः नैक्रूपो बृहदरूपः शिपिविष्टः प्रकाशनः ओज तेजोद्युतिधरः प्रकाश आत्मा प्रतापनः
ऋद्ध स्पष्टाक्षरो मंत्र चंद्रांशु भास्कर द्वितीय अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्यभवत्नाथः पवनः पावनो अनलः कामः कामकृत कांतः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखंडी नहुषो वृषः क्रोधा क्रोधकृत कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्रान्दो वासवानुजः अपाम निधिर्धिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वर्दो वायुवाहनः स्कंदः स्कंदधरो धुर्यो वर्दो वायुवाहनः वासुदेवो ब्रीहड भानु आदिदेवः पुरंदरः अशोक तारण तारः शूरः शौरी जनेश्वर अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविंदाक्षः पद्मगर्भः शरीरभृत महर्धिरिद्धो वृद्धात्मा महाक्षो गरुड़ध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हर्यः सर्वलक्षण लक्षणियो लक्ष्मीवान समितिंजयः विक्षरो रोहितो मार्गो हेतु दामोदरः सह महीध्रो महाभागो वेगवानमिताशनः उद्भवः क्षोभो देवः श्रीगर्भः परमेश्वरः कर्ण कारणकर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थान्दो ध्रुवः पररद्वि परम स्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयोनयः वीरः शक्तिन्ता श्रेष्ठ धर्मो धर्मविदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावर स्थाणुः प्रमाण बीजं व्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो अभूर्धर्मयुपो महामखः नक्षत्रनेमी नक्षत्री क्षमः क्षामः समीहनः यज्ञ इजो महेज्यष्ट क्रतुः सत्रन सतागतीयः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तम सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः अनंतरूपो अनंतश्री जितमन्यु भयापः चतुरश्रो गंभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जन्नो जनजन्मादि भीमो भीम पराक्रमः आधार निल्योधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाण प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जराति भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञप्तिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत यकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकरित्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनंदनः स्रष्टा क्षितीशः पापनाशनः शंखभृन्नंदकी चक्री शार्ङ्गधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुध नमः इति वनमाली गदी शार्ङ्गी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णु वासुदेवो अभिरक्षतु महावराहो गोविंदः सुषेणः कनकांगदी गुह्यो गंभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वांगोजितः कृष्णो दृढ़ः संकर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महाम्नाः भगवान भगानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गतिसत्तमः सुधन्वा खंडपर शुरदारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृक् व्यासो वाचस्पति अयोनिजः त्रिसामा सामगः साम निर्वाण भेषजम भिषक संन्यासकृत क्षमः शांतो निष्ठा शांतियः परायणम् शुभांगः शांतिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः
अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत शिवः श्रीवत्सवक्षाः श्रीवासः श्रीप्तियः श्रीमता वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान्लोकत्रयाश्रयः स्वक्षः स्वंगः शतानंदो नंदिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वत् चक्षुर्निशः शाश्वतस्थिरः भूषो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमित विक्रमः कालनेमिनिः वीरः शौर्यः शूर्जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरियः कामदेवः कामपालः कामी कांतः कृतागमः अनिर्देशवपुर्विष्णु वीरो अनंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महावीः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतियः स्तोता रणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिर्नामयः मनोज्वस्तीर्थक्रो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुना हविः सद्गतियः सकृतियः सत्ता सद्भूतियः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलोनलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिमहारमूर्ति दीप्तमूर्ति अमूर्तिमान् अनेक मूर्तिरव्यक्तः शतमूर्तियः शताननः एको नैकः सवहकः कि यत्तत्पद्मनुत्तमम् लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमांगो वरांग चंदनांगदी वीरहा विषमः शून्यो घृताशीर्चलश्चलः अमानी मान्दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजोवृषो द्युतिधरः सर्वशस्त्रभृता वरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतियः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात समावर्तो अनिवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुतंतुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुंदरः कुंदः पर्जन्यः पावनोऽनिलः अमृताशोमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो औदुम्बरो अश्वत्थ चाणूरान्ध्रनिषूदनः सहस्रार्च्यः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिर्नघोऽचिन्त्यो भयकृत भयनाशनः अनुबृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमेता दमः अपराजितः सर्वस्हो नियंता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मप्रायणः अभिप्रायः प्रियार्होऽर्हः प्रियकृत प्रीतिवर्धनः विहायस्कतिर्ज्योतियः सुरुचिर्हुतभुग् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनंतो हुतभुग् भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकधिष्ठान मद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रः कुंडली चक्री विक्रम्यूर्जित शासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणा वरः विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः
वीरः रक्षणः संतो जीवनः पर्यवस्थितः अनंतरूपो अनंतश्री जित्मन्युग भयापहः चतुरश्रो गंभीरात्मा विदिशो व्यादिशो दिशः अनंतरूपो अनंतश्री जित्मन्युग भयापहः चतुरश्रो गंभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जन्नो जनजन्मादि भीमो भीम पराक्रमः आधारनिल्योधाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाण प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजराति भूर्भवः स्वस्तिरुस्तारः सविता प्रपितामहः यज्ञो यज्ञप्तिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकरित्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयंजातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शंखभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुध नमः इति वनमाली गदी शार्ङ्गी शंखी चक्री च नंदकी श्रीमान नारायणो विष्णु वासुदेवो अभिरक्षतु।